ॐ नमो भगवते वासुदेवाय। श्रीशुक उवाच इत्युक्तवन्तं पुरुषं पुरातनं महानुभावोऽखिलसाधुसम्मतः बद्धाञ्जलिर्बाष्पकलाकुले क्षणो भक्त्युद्गलो गद्गदया गिराब्रवीत्। बलिरुवाच अहो प्रणामाय कृतः समुद्यमः प्रपन्नभक्तार्थविधौ समाहितः यल्लोकपालैस्त्वदनुग्रहो मरैरलब्धपूर्वोपसदे सुरेऽर्पितः। श्रीशुक उवाच इत्युक्त्वा हरिमानम्य ब्रह्माणं स भवन्ततः विवेशसुतलं प्रीतो बलिर्मुक्तः सहासुरैः। एवमिन्द्राय भगवान् प्रत्यानीयत्रिविष्टपं पूरयित्वादितेः काममशासत्सकलं जगत्। लब्धप्रसादं निर्मुक्तं पौत्रं वंशधरं बलिं निशाम्य भक्तिप्रवणः प्रह्लाद इदमब्रवीत्। प्रह्लाद उवाच नेमं विरिञ्चो लभते प्रसादं न श्रीर्न शर्वः किमुतापरेते यन्नोऽसुराणामसि दुर्गपालो विश्वाभिवन्द्यैरपि वन्दिताङ्घ्रिः। यत्पादपद्ममकरन्दनिषेवणेन ब्रह्मादयः शरणदाश्नुवते विभूतिः कस्माद्वयं कुसृतयः खलयो न यस्ते दाक्षिण्यदृष्टिपदवीं भवतः प्रणीताः। चित्रं तवेहितमहोमितयोगमाया लीला विसृष्टभुवनस्य विशारदस्य सर्वात्मनः समदृशो विषमस्वभावो भक्तप्रियो यदसि कल्पतरुस्वभावः। श्रीभगवानुवाच वत्सप्रह्लादभद्रन्ते प्रयाहि सुतलालयं मोदमानस्वपौत्रेण ज्ञातीनां सुखमावह। नित्यं द्रष्टासि मां तत्र गदापाणिमवस्थितं मद्दर्शनमहाह्लादध्वस्तकर्मनिबन्धनः। श्रीशुक उवाच आज्ञां भगवतो राजन् प्रह्लादो बलिना सह बाढमित्यमलप्रज्ञो मूर्ध्याधाय कृताञ्जलिः परिक्रम्यादिपुरुषं सर्वासुरचमोपतिः प्रणतस्तदनुज्ञातः प्रविवेश महाबिलम्। अथाहोशनसंराजन् हरिर्नारायणोऽन्तिके आसीनमृत्विजां मध्ये सदसि ब्रह्मवादिनाम् ब्रह्मन् सन्तनुशिष्यस्य कर्मच्छिद्रं वितन्वतः यत्तत्कर्मसु वैषम्यं ब्रह्मदृष्टं समं भवेत्। शुक्र उवाच कुतस्तत्कर्म वैषम्यं यस्य कर्मेश्वरो भवान् यज्ञेशो यज्ञपुरुषः सर्वभावेन पूजितः मन्त्रतस्तन्त्रतश्छिद्रं देशकालार्हवस्तुतः सर्वं करोति निश्छिद्रं नाम संकीर्तनं तव। तथापि वदतो भूमन् करिष्याम्यनुशासनम् एतच्छ्रेयः परः पुंसां यत्तवाज्ञानुपालनम्। श्रीशुक उवाच अभिनन्द्य हरेराज्ञामुशना भगवानिति यज्ञच्छिद्रं समाधत्त बलेर्विप्रऋषिभिः सह। एवं बलेर्महीं राजन् भिक्षित्वा वामनो हरिः ददौ भ्रात्रे महेन्द्राय त्रिदिवं यत्परैर्हृतम्। प्रजापतिपतिर्ब्रह्मा देवर्षिपितृभूमिपैः दक्षभृग्वङ्गिरो मुख्यैः कुमारेण भवेन च कश्यपस्यादितेः प्रीत्यै सर्वभूतभवाय च लोकानां लोकपालानामकरोद्वामनं पतिं। वेदानां सर्वदेवानां धर्मस्य यशसः श्रियः मङ्गलानां व्रतानां च कल्पं स्वर्गापवर्गयोः उपेन्द्रं कल्पयाञ्चक्रे पतिं सर्वविभूतये
तदा सर्वाणि भूतानि भृशं मुमुदिरे नृप ततस्त्विन्द्रः पुरस्कृत्य देवयानेन वामनं लोकपालैर्दिवं निन्ये ब्रह्मणा चानुमोदितः प्राप्य त्रिभुवनं चेन्द्र उपेन्द्रभुजपालितः श्रिया परमया जुष्टो मुमुदे गतसाध्वसः ब्रह्मा शर्वः कुमारश्च भृग्वाद्यामुनयो नृप पितरः सर्वभूतानि सिद्धा वैमानिकाश्च ये सुमहत्कर्म तद्विष्णोर्गायन्तः परमाद्भुतम् धिष्ण्यानि स्वानि ते जग्मुरदितिं च शशंसिरे सर्वमेतन्मयाख्यातं भवतः कुलनन्दन उरुक्रमस्य चरितं श्रोतॄणामघमोचनम् पारं महिं न उरुविक्रमतो गृणानो यः पार्थिवानि विममे सरजांसि मर्त्यः किञ्जायमान उत जात उपैति मर्त्य इत्याह मन्त्रदृगृषिः पुरुषस्य यस्य य इदं देवदेवस्य हरेरद्भुतकर्मणः अवतारानुचरितं शृण्वन्याति पराङ्गतिम् क्रियमाणे कर्मणि दन्दैवे पित्र्येथ मानुषे यत्र यत्रानुकीर्त्येत तत्तेषां सुकृतं विदुः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे वामनावतारचरिते त्रयोविंशोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।